अथ श्री मृत्युंजय स्तोत्र रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शेञ्जिनीकृत पन्नगेश्वर मच्युतानलसायकम् क्षेप्रदग्ध पुरात्रयं त्रिदशालयेरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धि पदाम्बुजद्वयशोभितं भाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्ध कलेवरं भवनाशिनं भवमव्ययम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। मातवारण मुख्यचर्म कृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिद्ध तरङ्गिणी करसिक्तशीतजटाधरं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनं नारदादि मुनीश्वर स्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रिता मरपादपंशमनान्तकं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। यक्षराज सखं भगाक्षि हरं भुजङ्गविभूषणं शैलराज सुतापरिस्तृत चारुवाम कलेवरं श्वेडनील गलं परश्वध धारिणो मृगधारिणो चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञ विनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्ति फलप्रदं निखिलाघसङ्घनिबर्हणं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। भक्तवत्सल मर्चतां निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेय मनोपमं भूमिवारि
नभो हुताशन सोमपालित स्वाकृतिं चंद्रशेखर माश्रये मम किं करिष्यति वै यमः विश्वसृष्टि विधायिनं पुनरेव पालन तत्परम् संहरन्तमथ प्रपञ्च मशेषलोकनिवासिनां क्रीडयन्तमहर्निशं गणनाथयूतसमावृतं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेश वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्य पदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शेञ्जिनीकृतपन्नगेश्वर मच्युतानलसायकं शेप्रदग्ध पुरात्रयं त्रिदशालयेरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धि पदाम्बुजद्वयशोभितं भाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्ध कलेवरं भवनाशिनं भवमव्ययं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः मातवारण मुख्यचर्म कृतोत्तरीयमनोहरम् पंकजासन पद्मलोचन पूजितांग्री सरोरुहं देवसिद्ध तरंगिणी करसिक्त शीत जटाधरं चंद्रशेखर माश्रये मम
किं करिष्यति वै यमः कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनम् नारदादि मुनीश्वर स्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रिता मरपादपंशमनान्तकम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः यक्षराज सखं भगाक्षि हरं भुजङ्गविभूषणं शैलराज सुतापरिस्कृत चारुवाम कलेवरं श्वेदनील गलं परश्वध धारिणो मृगधारिणो चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञ विनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्ति फलप्रदं निखिलाघसङ्घनिबर्हणं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भक्तवत्सल मर्चतां निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेय मनोपमम् भूमिवारि नभो हुताशन सोमपालित स्वाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः विश्वसृष्टि विधायिनं पुनरेव पालन तत्परम् संहरन्तमथ प्रपञ्च मशेषलोकनिवासिनां क्रीडयन्तमहर्निशं गणनाथयूतसमावृतं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः
मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शेञ्जिनीकृतपन्नगेश्वर मच्युतानलसायकं क्षिप्रदग्ध पुरात्रयं त्रिदशालयेरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धि पदाम्बुजद्वयशोभितं भाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्ध कलेवरं भवनाशिनं भवमव्ययम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः मातवारण मुख्यचर्म कृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिद्ध तरङ्गिणी करसिक्तशीतजटाधरं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनं नारदादि मुनीश्वर स्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रिता मरपादपंशमनान्तकं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः यक्षराज सखं भगाक्षि हरं भुजङ्गविभूषणं शैलराज सुतापरिस्तृत चारुवाम कलेवरं श्वेडनील गलं परश्वध धारिणो मृगधारिणो चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञ विनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्ति फलप्रदं निखिलाघसङ्घनिबर्हणं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भक्तवत्सल
मर्चतां निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेय मनोपमम् भूमिवारि नभो हुताशन सोमपालितश्वाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परम् संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनां क्रीडयन्तमहर्निशं गणनाथयूतसमावृतं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्य पदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शेञ्जिनीकृतपन्नगेश्वर मच्युतानलसायकं शेप्रदग्ध पुरात्रयं त्रिदशालयेरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धि पदाम्बुजद्वयशोभितं भाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्ध कलेवरं भवनाशिनं भवमव्ययं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः मातवारण मुख्यचर्म कृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन
पूजिताङ्घ्रिसरोरुहम् देवसिद्ध तरङ्गिणी करसिक्त शीत जटाधर चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनं नारदादि मुनीश्वर स्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रिता मरपादपंशमनान्तकम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः यक्षराज सखं भगाक्षि हरं भुजङ्गविभूषणं शैलराज सुतापरिष्कृत चारुवाम कलेवरं श्वेदनील गलं परश्वध धारिणो मृगधारिणो चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञ विनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्ति फलप्रदं निखिलाघसङ्घनिबर्हणं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भक्तवत्सल मर्चतां निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेय मनोपमं भूमिवारि नभो हुताशन सोमपालित स्वाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः विश्वसृष्टि विधायिनं पुनरेव पालन तत्परम् संहरन्तमथ प्रपञ्च मशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूतसमावृतं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति
देवदेवं जगन्नाथं देवेश वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शेञ्जिनीकृतपन्नगेश्वर मच्युतानलसायकं क्षिप्रदग्ध पुरात्रयं त्रिदशालयेरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धि पदाम्बुजद्वयशोभितं भाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्ध कलेवरं भवनाशिनं भवमव्ययम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः मातवारण मुख्यचर्म कृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिद्ध तरङ्गिणी करसिक्तशीतजटाधरं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनं नारदादि मुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रिता मरपादपंशमनान्तकं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः यक्षराज सखं भगाक्षि हरं भुजङ्गविभूषणं शैलराज सुतापरिस्तृत चारुवाम कलेवरं श्वेदनील गलं परश्वध धारिणो मृगधारिणो चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञ विनाशिनं त्रिगुणात्मकं त्रिविलोचनं
भुक्तिमुक्ति फलप्रदं निखिलाघसङ्घनिबर्हणम् चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः भक्तवत्सल मर्चतां निधिमक्षयं हरिदम्बरम् सर्वभूतपतिं परात्परमप्रमेय मनोपमम् भूमिवारि नभो हुताशन सोमपालित स्वाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः विश्वसृष्टि विधायिनं पुनरेव पालन तत्परम् संहरन्तमथ प्रपञ्च मशेषलोकनिवासिनां क्रीडयन्तमहर्निशं गणनाथयूतसमावृतं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेश वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।